यजमानस्य उपात्तदुर्दक्षिणत्वारा श्री परमेश्वर प्रीत्यर्थं शुभे लोभने मुहूर्ते श्री महाविष्णुराज्ञया नमर्तमानस्य अद्य ब्रह्मणः विदीर्परार्थे श्वेतवराहकल्पे वैवस्वतमुन्नन्तरे कलियुगे प्रथमपादे नम्बोद्वीपे भरतवर्षे भरतखण्डे अस्मिन् वर्तमानव्यवहारिकजान्द्रमाणेन श्री प्रभवादिशिष्टतमोत्सराणां मध्ये श्री शुभगृह्णाम संवत्सरे दक्षिणायने वर्षऋतौ भाद्रपदमासे शुक्लपक्षे एकादश्यां वादरस्तवादरः भौमवादने शुभनक्षत्रे शुभयोगे शुभकर्ण एवं गणविशेषणप्रतिष्ठायां शुभरथौ श्रीमान् गोत्रः अस्य देवदेवस्य परमशिवगोत्रस्य परसिद्धिविनायकस्वामिन् अखण्डमहिमासिद्ध्यर्थं तेन सम्पूर्णदाद्ध्यर्थम् अखण्डभोगाभिवृद्ध्यर्थं देवदेवस्य देवदेव्याः परमानन्दसिद्ध्यर्थं परमचैतन्यतासिद्ध्यर्थम् अस्य देवानस्य गोत्रस्य पुनर्शलगोत्रस्य आर्द्रा नक्षत्रजातस्य अरविंद कुमार नामधेयः धर्मपत्नी हस्ता नक्षत्रजातवत्याः माधुरी नामधेयवत्याः रोहिणी नक्षत्रजातस्य विभव नामधेयस्य డిసెంబర్ 27 నక్షత్రాలు నవకి తిరుగుతూనే ఉంటాయి.